कार्यक्रम के पुण्यार्जक हैं श्री दिनेश सर्वेश अखिलेश पाटनी, AUM Capital Kolkata, www.aumcap.com for job opportunities and partnership. Contact aumcares@aumcap.com. ॐ ह्रीं श्रीं क्लीं ऐं अरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं जं जं जीं जीं छीं छीं द्रां द्रां द्रीं द्रीं द्रव द्रव। ॐ नमो हरते भगवते श्रीमते श्रीजी के कलशाभिषेकं करोमि स्वाहा। ऐं अरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं जं जं जीं जीं छीं छीं द्रां द्रां द्रीं द्रीं द्रव द्रव। ॐ नमो हरते भगवते श्रीमते श्रीजी के सर्गाभिषेकं करोमि स्वाहा। वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं जं जं जीं जीं छीं छीं द्रां द्रां द्रीं द्रीं द्राव द्राव। ॐ नमो हरते भगवते श्रीमते श्रीजी के सर्वोदि कलशाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीजी के सर्वोदि कलशाभिषेकं करोमि अर्घं निर्पामति स्वाहा। ह्रीं ऐं अरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं जं जं जीं जीं छीं छीं द्रां द्रां द्रीं द्रीं द्रव द्रव। ॐ नमो हरते भगवते श्रीमते श्रीजी के चतुष्कोल कलशाभिषेकं करोमि स्वाहा। ऐं अरं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं जं जं जीं जीं छीं छीं द्रां द्रां द्रीं द्रीं द्राव द्राव। ॐ नमो हरते भगवते श्रीमते श्रीजी के सुगंधित धारा कलशाभिषेकं करोमि स्वाहा। ॐ नमः सिद्धेभ्य, ॐ नमः सिद्धेभ्य, ॐ नमः सिद्धेभ्य श्री वीतरागाय नमः। ॐ ह्रीं नमो अर्यन्ताणं नमो सिद्धाणं नमो ऐर्याणं नमो याणं नमो लोहि सव्वसाणं चत्तारि मंगलम अरंते मंगलम श्री सिद्धे मंगलम साहु मंगलम केवली प्रणतो धम्मो मंगलम चत्तारि लघुत्मा अरंते लघुत्मा श्री सिद्धे लघुत्मा साहु लघुत्मा केवली प्रणतो धम्मो लघुत्मा चत्तारि शरणं पावजामि अरंते शरणं पावजामि श्री सिद्धे शरणं पावजामि साहु शरणं पावजामि केवली प्रणतो धम्मो शरणं पावजामि। ॐ ह्रीं श्री अनादि मूल मंत्रेभ्यो नमः शांतिं तुष्टिं पुष्टिं च कुरु कुरु स्वाहा। ॐ नमो अर्थे भगवते श्रीमते पार्श्व तीर्थंकराय द्वादशगण प्रेषिताय शुक्लध्यान पवित्राय सर्गाय संभूय सिद्धाय बुधाय परमात्मने परम सुखाय त्रैलोक्यमेव व्याप्ताय अनंत संसार जगमे वर्धनाय अनंत दर्शनाय अनंत वीर्याय अनंत सुखाय सिद्धाय बुधाय त्रैलोक्यवंशकराय सत्य ज्ञानाय सत्य ब्रह्मणे धनेन्द्र परामणमिताय ऋषि आदिका श्रावक श्राविका प्रमुख संघोष विनाशनाय घातिक विनाशनाय घातिक विनाशनाय अपायम अस्माकं रत्योम अतिकामम अतिकामम क्रोधम अग्निम सर्वशत्रुम सर्वसर्गम सर्वविघ्नम सर्वभयम सर्वराजभयम सर्वचोरभयम सर्वदुष्टभयम समृग्भयम सर्वात्मचक्रभयम सर्वपरमंत्रम सर्वशूलरोगम सर्वक्षयरोगम सर्वकुष्ठरोगम सर्वकुर्रोगम सर्वनर्मारीम सगजमारीम सर्वास्मारीम सगोमारीम सर्वमहिषमारीम सर्वधान्यमारीम सर्ववृक्षमारीम सर्वगलमारीम सर्वपत्रमारीम सर्वपुष्पमारीम सर्वलतामारीम सर्वफलमारीम सर्वराष्ट्रमारीम सर्वदेशमारीम सर्वविस्मारीम सविताल दाग्नि साग्निभ्याम सर्वेदनीयम सम्मोहनीयम सकर्माष्टकम। ओम सुदर्शन महाराज चक्र विक्रम तेजोबल शौर्य वीर्य शांतिम सौजनानंदनम सभव्यानंदनम सगोकुलानंदनम सर्वग्राम नगर खेत कर्व मंत्रपतनोन्मुख स्वाहानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजमानानंदनम सर्वदुःख मानहान दय दय पच पच कुट कुट शीघ्रं शीघ्रं यस्सुखं त्रिषु लोकेषु व्याधि वर्षं वर्जितम् अभयं क्षेमारोग्यं स्वस्तिरस्तु विद्यते शिवमस्तु सदास्तु कुल गोत्र धन्नानं सदास्तु श्री सब अजित संभव अभिनंदन सुमति पद्म पुत्र शीतल श्याम सासुपूज्य विमल अनंत धर्म शांति कुंत हर मलिमुषोत नम्मी नेमी पार्षणा वर्धमान इत्यभ्य नमः इत्यनेन मन्त्रेणोग्रात् गन्धर्वदावर्षणम्। ॐ नमो अर्थे भगवते श्रीमते पक्षिणा से दोषकम से देव तेजोमूर्ते नमः श्री। शांतिनाथाय शांतिग्राह सविघ्नाशाय सर्वका प्रत्युनाशनाय सर्वक्षोभद विनाशाय छाना विनाशनाय ओम राम ह्रीं रूं रों र अस्य अवसरं नमः देशस्य चतुर्विक संघस्य तथैव सर्व विश्वस्य मम दर्शनार्थी च पूजनार्थी च श्री दिगंबर जय समाज नागौर सर शांतिम गुरु गुरु तुष्टिम गुरु गुरु पुष्टिम गुरु गुरु वसट स्वाहा। संपूजकानां प्रतिपालकानां यतेन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शान्तिं भगवान जिनेन्द्र करोतु शान्तिं भगवान जिनेन्द्र करोतु शान्तिं भगवान जिनेन्द्र। संसार सोषां दशामुपगता शुचजीविताश तत्पादपङ्कजरजो मर्तदिग्धदेह मर्त्या भवन्ति मकरजलतुल्यरूप। ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः। सर्वपदशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः। सर्वपदशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः। सर्वपदशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः। सर्वपदशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः। सर्वपदशान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं जगशान्तिकराय श्री शान्तिनाथाय नमः। सर्वपदशान्तिं कुरु कुरु स्वाहा। ॐ 2400 तीर्थंकर भगवान शांतारक अनुकूल प्राप्त अर्घम निर्पामति स्वाहा। इस कार्यक्रम के पुण्यार्चक थे श्री दिनेश सर्वेश अखिलेश पाटनी, AUM Capital Kolkata, www.aumcap.com for job opportunities and partnership. Contact aumcares@aumcap.com.